श्रीहरिहराष्टोत्तरशतनामस्तोत्रम् ॐ गोविन्दाय नमः ॐ माधवाय नमः ॐ मुकुन्दाय नमः ॐ हरये नमः ॐ मुरारये नमः ॐ शम्भवे नमः ॐ शिवाय नमः ॐ ईशाय नमः ॐ शशिशेखराय नमः ॐ शूलपाणये नमः ॐ दामोदराय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ वासुदेवाय नमः धराय नमः ॐ अन्धकरिपवे नमः ॐ हराय नमः ॐ नीलकण्ठाय नमः ॐ वैकुण्ठाय नमः ॐ कैटभरिपवे नमः ॐ कमटाय नमः ॐ अब्जपाण नमः ॐ भूतेशाय नमः ॐ कण्डपरशवे नमः ॐ मृडाय नमः ॐ चण्डिकेशाय नमः ॐ विष्णवे नमः ॐ नृसिंहाय नमः ॐ मधुसूदनाय नमः ॐ चक्रपाणये नमः पतये नमः ॐ गिय नमः ॐ शङ्कराय नमः ॐ चन्द्रचूडाय नमः ॐ नारायणाय नमः ॐ असुरनिबर्हणाय नमः ॐ शार्गपाणये नमः ॐ मृत्युञ्जयाय नमः ॐ नमः ॐ विषमीक्षणाय नमः ॐ कामक्षत्रवे नमः ॐ श्रीकान्ताय नमः ॐ पीतवसनाय नमः ॐ अम्बुदनिलाय नमः ॐ शौरये नमः ॐ ईशानाय नमः ॐ वसनाय नमः ॐ त्रिदशैकनाथाय नमः ॐ लक्ष्मीपतये नमः ॐ मधुरिपवे नमः ॐ पुरुषोत्तमाय नमः ॐ आद्याय नमः ॐ श्रीकण्ठाय नमः ॐ दिग्वसनाय नमः शान्ताय नमः ॐ पिनाकपाणये नमः ॐ आनन्दकन्दाय नमः ॐ धरणीधराय नमः ॐ पद्मनाभाय नमः ॐ सर्वेश्वराय नमः ॐ त्रिपुरसूदनाय नमः ॐ देवदेवाय नमः ॐ ्रह्मण्यदेवाय नमः ॐ गरुड्वजाय नमः ॐ शङ्कपाणये नमः ॐ त्रक्ष्याय नमः ॐ उरगाभरणाय नमः ॐ बालमृगाङ्कमौलिने नमः ॐ श्रीरामाय नमः ॐ राघवाय नमः ॐ रामेश्वराय नमः ॐ रावणारये नमः ॐ भूतेशाय नमः ॐ मन्मतरिपवे नमः प्रमताधिनाथाय नमः ॐ चाणोरमर्दनाय नमः ॐ हृषिकपतये नमः ॐ मुरारये नमः शोलिने नमः ॐ गिरीशाय नमः ॐ रजनीशकलावतंसाय नमः ॐ कंसप्रणाशनाय नमः ॐ सनातनाय नमः ॐ केशिनाशाय नमः ॐ बर्गाय नमः ॐ त्रिनेत्राय नमः ॐ भवाय नमः ॐ भूतपतये नमः ॐ पुरारये नमः ॐ गोपीपतये नमः ॐ यदुपतये नमः ॐ वसुदेवसूनवे नमः ॐ कर्पूरगौराय नमः ॐ वृषभध्वजाय नमः ॐ फालनेत्राय नमः ॐ गोवर्धनोद्धरणाय नमः ॐ धर्मधूरिणाय नमः ॐ गोपाय नमः ॐ स्थाणवे नमः ॐ त्रिलोचनाय नमः ॐ पिनाकधराय नमः ॐ स्मरारये नमः ॐ कृष्णाय नमः ఓం య నమ కమలాకరాయ నమ కల్మషారయే నమ విశ్వేశ్వరాయార్ద్రజటాయ శ్రీహరిహరాష్టోత్తరశతనామావళి సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి